अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। अद्य प्रभृति परिवर्तिताः भवेयुः डिजिटल पेमेंट इत्यनेन अथ बैंक सुविधया सम्बद्धाः नियमाः। प्रत्येकस्मिन् देयराशौ द्विस्तरीयं प्रमाणनं भवेत् अनिवार्यम्। अद्य प्रभृति देशे समारब्धं भवेत् जनगणना प्रक्रियायाः प्रथमं चरणं। चरणद्वये पूर्णा भविष्यति एषा प्रक्रिया। प्रथमवारम् आङ्किकीयप्रणाल्या पूर्णा भवेत् प्रक्रिया। संसदः अर्थसङ्कल्पसत्रे सदनयोः विशिष्टं विधेयकं चर्चार्थं पारितं च कर्तुम् अस्ति सूचीबद्धम्। एविएशन टर्बाइन फ्यूल इत्यनेन सम्बद्धं सांविधिकसङ्कल्पपत्रं भवेत् उपस्थापितम्। प्रधानमन्त्री अथ च भाजपेति दलस्य प्रमुखप्रचारकर्ता नरेन्द्र मोदी अद्य असमराज्ये कुर्यात् निर्वाचनप्रचारम्। अपरत्र राजनाथसिंहः केरलम् इत्येतस्मिन् राज्ये नैर्वाचनिकप्रचारयात्राः कुर्यात्। कांग्रेस टीएमसी इत्येते दले समेत्य वामपन्थीदलानि अपि प्रचारार्थं दिग्गजान् क्षेत्रेषु अवातारयन्। डोनाल्ड ट्रम्प इत्यस्य वचनविशेषः यत् द्विसप्ताहाभ्यन्तरे समाप्तः भवेत् ईरान देशेन सह संघर्षः। ईरान देशेन पुनः संयुक्तराज्य अमेरिका देशेन सह संवादार्थं वस्तुतः निराकृतम्। विदेशमन्त्रिणः अराघची इत्यस्य कथनानुसारम् ईरान देशः स्थले आक्रमणार्थमस्ति सिद्धः। चतुर्थवारस्य विजेता इटली देशः फीफा विश्वचषक प्रतिस्पर्धार्थं नैव कृतः अतिक्रान्तः। प्लेऑफ इत्येतस्मिन् बोस्निया हर्जेगोविना इत्यनेन प्रदत्तः पराजयः। प्रधानमन्त्री नरेन्द्र मोदी अद्य असमराज्यस्य विभिन्नेषु क्षेत्रेषु प्रचारयात्राः कुर्यात् अथ जनसभां सम्बोधयेत्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः एषा नैर्वाचनिकी यात्रा विशेषरूपेण गोगामुख धेमाजी विश्वनाथ सदृशेषु महत्त्वपूर्णक्षेत्रेषु भवेत्, यत्र असौ प्रातः 11 वादने गोगामुखनगरस्य जनतां सम्बोधयेत्, अथ मध्याह्ने 1 वादने विश्वनाथक्षेत्रस्य जनतां सम्बोधयेत्। प्रधानमन्त्री असमराज्ये प्रचाल्यमानानां विभिन्नानां विकासकार्याणां विषयेषु अपि जनैः समं तत्र संवादं साधयेत्। प्रधानमन्त्री नरेन्द्र मोदी अहमदाबाद नगरे साणन्द जीआईडीसी इत्यत्र स्थिते केन्स् सेमिकॉन प्लांट इत्याख्यस्य संयन्त्रस्य उद्घाटनं कृतवान्। एतत् संयन्त्रम् आउटसोर्स सेमीकंडक्टर असेंबली एंड टेस्ट इत्येतदर्थं समर्पितमस्ति। संयन्त्रस्य एतस्य सर्वचरणानां पूर्तेः समनन्तरम् एतस्य उत्पादनक्षमता प्रतिदिनं 63 लक्ष यूनिट मिता भविष्यति। भारतस्य सेमीकंडक्टर इति अभियानान्तर्गतं माइक्रोन प्रविधेः अनन्तरं वाणिज्यिकोत्पादनं समारब्धवती एषा द्वितीया सेमीकंडक्टर सुविधा भविष्यति। एषा स्वदेशी सेमीकंडक्टर सेवा विनिर्मितिक्षमतायाः निर्माणे विशिष्टं योगदानं करिष्यति। एतेन संयन्त्रेण भारतस्य सेमीकंडक्टर इत्यभियानं नूतनां गतिं प्राप्स्यति। सहैव गुजरातराज्यं वैश्विक सेमीकंडक्टर विनिर्माणकेन्द्रत्वेन स्थापितं कर्तुं प्रयासान् अपि दृढान् करिष्यति। महावीर जयन्त्याः पावने अवसरे ह्यः प्रधानमन्त्री नरेन्द्र मोदी सम्राट् सम्प्रति संग्रहालयस्य शुभारम्भं कृतवान्। एषः संग्रहालयः गुजरातराज्यस्य राजधान्यां गान्धीनगरे कोबातीर्थे स्थितमस्ति। प्रधानमन्त्री एतस्मिन् अवसरे दुर्लभहस्तलिपीनां सङ्ग्रहम् अवलोकितवान्। संग्रहालयः एषः मुख्यतया अशोकस्य पौत्रस्य जैनधर्मप्रचारकस्य सम्राजः सम्प्रतेः नाम्ना स्थापितमस्ति। अत्र पारम्परिकप्रदर्शिन्यः आधुनिकरीत्या आङ्किकीयप्रविधिना दृश्यश्रव्योपकरणैः च प्रदर्शिताः सन्ति। सप्तखण्डात्मकः एषः संग्रहालयः जैनमतस्य परम्पराः विशेषतया प्रदर्शयति। प्राचीनतम दुर्लभावशेषाणां जैनकलाकृतीनां पारम्परिकरिक्थानां च संरक्षणं प्रदर्शनं च अत्र क्रियते। प्रधानमन्त्री तत्र उक्तवान् यत् अधुना विश्वे यादृशम् अशान्तं वातावरणमस्ति, एतस्यां स्थितौ जैनधर्मस्य शान्तिसन्देशप्रसारकस्य संग्रहालयस्य एतस्य भूमिका विशिष्टा भवेत् इति। आज दुनिया में
जिस तरह के हालात हैं, जिस तरह विश्व अस्थिरता और अशांति की आग में झुलस रहा है, इस म्यूजियम की विरासत, इसका संदेश केवल भारत ही नहीं बल्कि पूरी मानवता के लिए बहुत अहम है। प्रधानमंत्री नरेंद्र मोदी तत्र जैनाचार्येण श्रीपद्मसागर सूरीजी महाराजेन सह अपि मेलनं कृतवान्। संसदः अर्थसंकल्पनासत्रस्य द्वितीयचरणस्य अन्तर्गतम् अद्य उभयोः सदनयोः नैकानि विधायिकार्याणि सूचीबद्धानि सन्ति। लोकसभायाम् अद्य विधेयकद्वयं विचारार्थं प्रस्तुते भवेताम्। तत्र हि ऐषमः जनविश्वास उपबन्ध संशोधन विधेयकं प्रस्तुतं भवेत्। विधेयकमेतत् वाणिज्योद्योग मन्त्रालयपक्षतः जितेन्द्र प्रसादः प्रस्तुतं कुर्यात्। तत्रैव उच्चसदने अपि विधेयकद्वयं विचारार्थम् अथ पारितं कर्तुम् उपस्थापितं स्यात्। राज्यसभायां तावत् केन्द्रीय सशस्त्रारक्षि बलसम्बद्धं विधेयकं प्रस्तुतं भवेत्। तत्रैव च चर्चा जायेत। डिजिटल पेमेंट इत्यनेन अथ बैंक सुविधया सम्बद्धाः नियमाः अद्य प्रभृति परिवर्तिताः भवेयुः। प्रत्येकस्मिन् देयराशौ साम्प्रतं द्विस्तरीयं प्रमाणनम् अनिवार्यं भवेत् इति अवधानयोग्यः विषयः। अद्य प्रभृति देशे जनगणना प्रक्रियायाः प्रथमं चरणं समारब्धं भवेत्। जनगणना प्रक्रिया एषा चरणद्वये पूर्णा भविष्यति। प्रथमवारं तावत् आङ्किकीयप्रणाल्या एषा प्रक्रिया पूर्णा भविष्यति। केन्द्र प्रशासनेन पञ्चदशस्य वित्तायोगस्य अनुदानान्तर्गतम् 8 राज्येभ्यः सार्ध-2,000 कोटिमितः राशिः प्रदत्तः। छत्तीसगढ़, गुजरात, मध्यप्रदेश, पञ्जाब, सिक्किम इत्येतेषां ग्रामीणस्थानीयनिकायेभ्यः विगतस्य वित्ताब्दस्य बद्धानुदानं प्रदत्तमस्ति। सहैव हिमाचलप्रदेश, ओडिशा, सिक्किम, त्रिपुरा इत्येतेषां बद्धानुदानस्य अवशिष्टः राशिः अपि प्रेषितः अस्ति। एतस्य उद्देश्यं ग्रामीणस्थानीयशासनस्य इतोपि दृढीकरणमस्ति। पञ्चायती राज मन्त्रालयेन विभिन्नराज्येभ्यः प्रदत्तराशिः अपि समुत्कृष्टः अस्ति। भाजपा दलेन असम विधानसभा निर्वाचनार्थं गुवाहाट्यां स्वकं संकल्पपत्रं प्रकाशितम्। एतस्मिन् अवधौ भाजपा नेतारः निर्मला सीतारामन्वर्या, सर्बानन्द सोनोवालः, हेमंत बिस्वा शर्मा, दिलीप सैकिया अन्ये चापि तत्र उपस्थिताः आसन्। भाजपा दलस्य वरिष्ठनेत्री निर्मला सीतारामन्वर्या तत्र उक्तवती यत् दलस्य संकल्पपत्रं विगतस्य वर्षदशकस्य उपलब्धिषु आधारितमस्ति। भाजपा दलेन पश्चिमबंगाल विधानसभा निर्वाचनार्थं 13 प्रत्याशिनां चतुर्थसूची प्रकाशिता अस्ति। दलेन मयनागुडी निर्वाचनक्षेत्रे प्रत्याशी अपि परिवर्तितः। सम्प्रति एतस्मात् निर्वाचनक्षेत्रात् दालिम रॉय इत्यसौ निर्वाचनिकरणे सहभागितां कुर्यात्। भाजपा दलेन एतावता 88,200 निर्वाचनक्षेत्रेभ्यः प्रत्याशिनां घोषणा कृता। अधुना च 6 आसनेभ्यः प्रत्याशिनां नामोद्घोषणम् अवशिष्टमस्ति। असम राज्यस्य सोनितपुरे नैर्वाचनिकसभां सम्बोधयन् भाजपेति दलस्य वरिष्ठनेता अथ रक्षामन्त्री राजनाथसिंहः कांग्रेस दले वाक्प्रहारं कृतवान्। राजनाथसिंहः कांग्रेस दलीये प्रशासने असम राज्येन समं सर्वदा वैमात्रिकव्यवहारपरम् आरोपं ख्यापितवान्। असौ कथितवान् यत् कांग्रेस दलस्य शासनावधौ उग्रवादस्य अशान्तेः च वार्ता भवति स्म, परञ्च यदारभ्य असमराज्ये भाजपा प्रशासनं समागतं तदारभ्य प्रदेशस्य विकासपरेषु विषयेषु एव तत्र चर्चा भवति इति। डोनाल्ड ट्रम्प इत्यस्य वचनविशेषः यत् 2 सप्ताहाभ्यन्तरे एव समाप्तः भवेत् ईरान देशेन सह संघर्षः। तत्रैव ईरान देशेन पुनः संयुक्तराज्य अमेरिका देशेन सह संवादार्थं निराकृतमस्ति। तावत् ईरान देशस्य विदेशमन्त्रिणः अरागची इत्यनेन यत् कथितं तदनुसारम् ईरान देशः स्थले साम्प्रतम् आक्रमणं कर्तुं सिद्धः अस्ति। चतुर्थवारस्य विजेता इटली देशः फीफा विश्वचषक प्रतियोगिताम् अतिक्रान्तवत्। प्ले ऑफ इत्येतस्मिन् बोस्निया हर्जेगोविना इत्यनेन इटली देशाय पराजयः प्रख्यापितः। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।